सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सर्वेभ्यो नमांसि। अहं डॉक्टर प्रियंका सिन्हा मूलतः उत्तरप्रदेशस्य देवरिया जनपदतः अस्मि। मम उच्चशिक्षा काशी हिन्दू विश्वविद्यालयस्य संस्कृतविभागतः सञ्जाता। सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयेन सम्बद्धः रानी पद्मावती तारा योगतन्त्र आदर्श संस्कृत महाविद्यालयः शिवपुरे वाराणस्याम् इत्यस्यां संस्थायाम् अतिथि व्याख्याता साहित्यम् इत्यस्मिन् पदे सेवाकार्यं कुर्वन् अस्मि। अद्य मया यः विषयः भवतां समक्षे उपस्थाप्यते तस्य शीर्षकः वर्तते काव्यप्रकाशस्य काव्यलक्षणस्वरूपम्। सर्वप्रथमः मनसि प्रश्नः आगच्छति यत् किं काव्यप्रकाशः, तर्हि उत्तरं भविष्यति काव्यं प्रकाश्यते प्रतीयते ज्ञायते यस्मात् सः काव्यप्रकाशः, अर्थात् येन माध्यमेन काव्यस्य प्रकाशनं प्रतीतिः ज्ञानं भवति सैव काव्यप्रकाशः। अयं काव्यप्रकाशः अलङ्कारशास्त्रस्य अद्वितीयः तथा समन्वयात्मकः ग्रन्थः वर्तते। एकादशशताब्द्याम् आचार्यममटेन विरचितः ग्रन्थोऽयम् अलौकिकः वर्तते। वाग्देवतावतारः आचार्यममटः ग्रन्थस्य आरम्भे विघ्नानाम् अपघाताय दशोल्लासेषु प्रथमोल्लासे मङ्गलाचरणं कृतं। तदनन्तरं काव्यप्रयोजनं कारणं स्वरूप तथा काव्यभेदानां क्रमशः वर्णनं कृतवान्। ममटाचार्यस्य काव्यलक्षणस्य विचारात् पूर्वम् अन्यैः आचार्यैः प्रस्तावितलक्षणानाम् अवलोकनं कुर्मः। सर्वप्रथमः अलङ्कारशास्त्रस्य अर्थात् काव्यालङ्कारशास्त्रस्य प्रथमः आचार्यः भामहः वर्तते। तस्य लक्षणं वर्तते शब्दार्थौ सहितौ काव्यं गद्यपद्यं च तद्विधा। रुद्रटः ननु शब्दार्थौ काव्यं वामनरीतिरात्मा काव्यस्य, अर्थात् वामनमतानुसारं काव्यस्य आत्मा रीतिः वर्तते। दण्डे शरीरं तावदिष्टार्थ विवच्छिन्ना पदावली। आनन्दवर्धनः काव्यस्यात्मा ध्वनिः। कुन्तकः शब्दार्थौ सहितौ वक्रकविव्यापारशालिने बन्धे व्यवस्थितौ काव्यं तद्विदाह्लादकारिणी। विश्वनाथः वाक्यं रसात्मकं काव्यं। जगन्नाथः वदति रमणीयार्थं प्रतिपादकः शब्दः काव्यम्। अस्य लक्षणस्य अनन्तरम् आचार्यममटेन काव्यप्रकाशस्य प्रथमोल्लासे लक्षणविषये किं किम् उक्तः, अर्थात् लक्षणविषये किं किं वैशिष्ट्यं वर्तते पश्यामः। एवम् अस्य कारणमुक्त्वा स्वरूपम् आह, अर्थात् आचार्यममटेन काव्यस्वरूपस्य पूर्वम् अस्य अर्थात् काव्यस्य कारणं हेतुः उक्त्वा काव्यस्वरूपं कथ्यते। काव्यस्वरूपम् अर्थात् काव्यलक्षणं किम् अस्ति पश्यामः। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि। सर्वप्रथमः अन्वयः कथं भवति पश्यामः। शब्दार्थौ तत् काव्यम् अदोषौ सगुणौ अनलङ्कृति पुनः क्वापि। अर्थः वर्तते एतादृशः शब्दार्थौ काव्यं भवति यत् काव्यत्वविघातकाः दोषैः रहितम् एवञ्च माधुर्यादिगुणत्रययुक्तं तथा सर्वत्र सामान्यतः अलङ्कारसहितं परञ्च क्वचित् स्फुटालङ्कारैः रहितः भव। हिन्द्याम् अर्थः वर्तते दोषों से रहित माधुर्यादि गुणों से युक्त एवं साधारणतः अलंकार से युक्त, परंतु कहीं कहीं रसादि के प्रधान होने के कारण स्फुट अर्थात स्पष्ट अलंकारों से रहित शब्द और अर्थ की समष्टि भी काव्य कहलाती है। एतावत् पर्यन्तं सामान्यतः अर्थः ज्ञातवन्तः, परञ्च अस्मिन् लक्षणे किं वैशिष्ट्यः वर्तते वयं जानीमः। अस्मिन् लक्षणे
तत्पदं काव्यस्य सर्वनाम विशेषण रूपेण विद्यमानः वर्तते। प्रायः सर्वनाम पदं पूर्वपरामर्शकः भवति। अतः पूर्वस्यां कारिकायाम् आगतं काव्यं यशस्ये इत्यस्मिन् वाक्ये काव्यम् इत्यस्मात् प्रयोगात् पुनरुक्ति परिहारं कृत्वा अत्र तत् इति पदं प्रयुक्तः। इदं पदं पूर्वप्रयुक्तं काव्यम् इत्यस्य पदस्य परामर्शकोऽस्ति। इदं तत्पदं लक्ष्यमस्ति। तथा च अदोषादि विशेषणत्रय विशिष्टशब्दार्थौ लक्षणम् अस्ति। विशेष्यपदं शब्दार्थौ विशेषणत्रयम् अदोषौ सगुणौ अनलङ्कृति पुनः क्वापि एतेषां वैशिष्ट्यं किमस्ति क्रमशः पश्यामः। शब्दार्थौ इत्यस्मिन् द्वन्द्वसमासः तथा लौकिकविग्रहो विद्यते। शब्दश्च अर्थश्च इति शब्दार्थौ इदं विशेष्यपदं प्रथमाविभक्तेः द्विवचनरूपम् अस्ति। लक्षणे अस्य विशेषणत्रयं प्रस्तुतम्। अर्थात् शब्दार्थौ कथं भवेयुः एतद् अर्थं विशेषणत्रयं प्रयुक्तम्। अतः क्रमशः वैशिष्ट्यं पश्यामः। अदोषौ इत्यस्मिन् विशेषणपदे नए बहुव्रीहि समासः विद्यते। अस्यालौकिकविग्रहोऽस्ति। अविद्यमानः दोषः ययोः इति अदोषौ। अत्रापि विशेष्यपदानुसारं द्विवचनं वर्तते। नए शब्दस्य षड् अर्थाः भवन्ति। किमस्ति श्लोकमाध्येन जानीमः। तत्सादृश्यं तदन्यत्वं तदल्पत्वं विरोधिता आप्राशस्त्यम् अभावश्च नैयर्थाः षट् प्रकृतिताः। अत्र अदोषौ इत्यस्मिन् पदे ईषद् अर्थे अनुदरा कन्या अलवणा यवागुः सदृशः समासः अभवत्। प्रश्नः भवति कथं प्रकारकानां दोषाः वर्जनीयाः। तर्हि उत्तरम् आगच्छति यत् ईषत् दोषैः सह काव्यत्वहानिः न भवति। तथा च च्युतसंस्कारादि रसापघातकाः प्रबलदोषैः रहितं शब्दार्थौ काव्यं भवेत्। अतः च्युतसंस्कारादि प्रबलदोषाः वर्जनीयाः। द्वितीय विशेषण वर्तते सगुणौ। द्वितीय विशेषणपदस्य प्रयोगः किमर्थम् अलङ्कारस्य पूर्वम् अस्ति? यतोहि गुणः रसस्य आत्मनः धर्मः तथा अलङ्कारः शब्दार्थौ शरीरस्य धर्मः विद्यते। अतः पूर्वं प्रयुक्तः। निर्गुणरहितम् इत्यस्य अतिव्याप्तेः निवारणार्थं सगुणौ विशेषणं त्रय लक्षणो अस्ति। माधुर्य औजः प्रसादाख्या ये गुणास्तत्सहितावित्यर्थः अथवा गुणत्रययुक्तं शब्दार्थौ काव्यं। गुणानां रसैकनिष्ठत्वे अपि परम्परया तदभिव्यञ्जकशब्दार्थनिष्ठत्वम् इति भावः। अर्थात् गुणानां धर्म रसैव वर्तते, परञ्च तस्य रसस्य अभिव्यञ्जकाः शब्दार्थौ एव स्तः। अतः सगुणौ शब्दार्थौ प्रयुक्तः। अष्टमोल्लासे उक्तमपि गुणवृत्त्या पुनस्तेषां वृत्तिः शब्दार्थयो मता। ये रसस्याङ्गिनो धर्मः शौर्यादयो इवात्मनः उत्कर्षहेतवस्ते स्युर्चलस्थितयोः गुणाः। अस्य रसस्य व्यञ्जकाः वर्णसङ्घटनाः सन्ति यथा आचार्येण उक्तमपि। वर्णाः समासो रचना तेषां व्यञ्जकतामिताः। माधुर्यगुणस्य व्यञ्जकाः के वर्णाः सन्ति पश्यामः।
मूर्धनि वर्गान्त्यगः अटवर्गारलौ लघु अवृत्तिर्मध्यवृत्तिर्वा माधुर्ये घटना तथा। उदाहरणं पश्यामः। अर्थात माधुर्यगुणस्य उदाहरणमस्ति अनङ्गरङ्गप्रतिमं तदङ्गं भङ्गी विरङ्गे कृतमानताङ्ग्य कुर्वन्ति यूनां सहसा यथैतः स्वान्तानि शान्ता परचिन्तनानि। तृतीय विशेषणपदं वर्तते अनलङ्कृती पुनः क्वापि। अत्र अनलङ्कृती इदं पदम् अलङ्काररहितम् अतिव्याप्तिवारणाय प्रयुक्तम्। इदं न लक्षणघटकं किन्तु सालङ्काराविति विशेषणं ग्राह्यते। एवञ्च इदं पदम् अर्थात् अनलङ्कृती स्फुटरहितम् इत्यस्मिन् अर्थे ईषद् अर्थं व्यनक्ति। अयं भावः यत् इत्यस्मिन् पदे ईषद् अर्थे न बहुव्रीहि समासः विद्यते। यथा अविद्यमानः अलङ्कारः ययोः इति अनलङ्कृति। अलवणायवागुः अनुदरा कन्या सदृशः समासः वर्तते। वृत्तिमाध्यमेन आचार्य ममटः स्पष्टं कृतवान् यत् सर्वत्र सालङ्कारौ क्वचित् स्फुटालङ्कारविरहेऽपि न काव्यत्वहानिः। अर्थात् सर्वेषु स्थानेषु अलङ्कारसहितं शब्दार्थौ परञ्च यत्र कुत्रापि रसादेः प्रतीतिः भवति तस्य अलङ्काररहिते सत्यपि काव्यं भवितुं शक्यते। उदाहरणमपि ममटः दत्तवान्। अतः वयं पश्यामः। यः कौमारहरः स एव हि वरस्ता एव चैत्रक्षपा स्ते चोन मिलितमालती सुरभयः प्रौढा कदम्बानिलः सा चैवास्मि तथापि तत्र सुरता व्यापारलीलाविधौ रेवारुधसिवेतसेतरुतले चेतः समुत्कण्ठते। अत्र स्फुटो न कश्चित् अलङ्कारः रसस्य च प्राधान्यान्नालङ्कारता। एतस्मिन् श्लोके कश्चिदपि अलङ्कारः स्फुटः अर्थात् स्पष्टं नास्ति। परञ्च रसस्य प्रधानात् रसवद् अलङ्कारे अपि न कथयितुं शक्यते। एवं प्रकारेण ममटेन प्रतिपादितं काव्यलक्षणस्य वैशिष्ट्यं वर्तते। अतः वयं सर्वे विस्तरेण पठितवन्तः। एतस्य लक्षणोपरि अन्यपरवर्ती आचार्यैः विशेषणत्रयपदानाम् आलोचना खण्डनं कृतः। परञ्च अत्र केवलम् आचार्याणां नाम दीयते। विश्वनाथः, पण्डितराजजगन्नाथः, नागेशभट्टः इत्यादयः। सर्वेभ्यो नमो नमः। धन्यवादाः।